ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवा पाठावल्याः द्वितीयभागस्य एकादशः पाठः। एकादशः अकारान्तः पुल्लिङ्गः एकादश शब्दः प्रथमा विभक्तिः एकवचनं। पाठः अकारान्तः पुल्लिङ्गः पाठशब्दः प्रथमा विभक्तिः एकवचनम्। एकादशः विशेषणं, पाठः विशेष्यः। एकश्च दश च एकादश, एकादशानां पूर्णः एकादशः। 11वां पाठ। स्वार्थपरः केसरी। स्वार्थपरः अकारान्तः पुल्लिङ्गः स्वार्थपरशब्दः प्रथमा विभक्तिः एकवचनं। केसरी नकारान्तः पुल्लिङ्गः केसरिन् शब्दः प्रथमा विभक्तिः एकवचनं। स्वार्थपरः विशेषणं, केसरी विशेष्यः। स्वार्थः परं यस्य सः स्वार्थपरः। केसरः अस्यास्ति इति केसरी। स्वार्थी सिंह। अथ कस्मिन्नपि विपिने वसत् कश्चित् सिंहः। अथ अव्ययः कस्मिन्। सर्वनाम नपुंसकलिङ्ग किं शब्दः सप्तमी विभक्तिः एकवचनम्। अपि अव्ययः विपिने अकारान्तः नपुंसकलिङ्ग विपिनशब्दः सप्तमी विभक्तिः एकवचनम्। अवसत् वसनिवासी धातुः लङ्लकार प्रथमपुरुषः एकवचनं। कश्चित् अव्ययः सिंहः अकारान्तः पुल्लिङ्गः सिंहशब्दः प्रथमा विभक्तिः एकवचनं। कस्मिन् विशेषणं विपिने विशेष्यः। कश्चित् विशेषणं सिंहः विशेष्यः। किसी जंगल में कोई सिंह रहा। विनायासं कथं भोजनं लभेय इति बुद्ध्या स उपायं चिन्तितवान्। विना अव्ययः आयासम् अकारान्तः पुल्लिङ्गः आयासशब्दः द्वितीया विभक्तिः एकवचनं। कथम् अव्ययः भोजनम् अकारान्तः नपुंसकलिङ्ग भोजनशब्दः द्वितीया विभक्तिः एकवचनं। लभेय दुर्लभश् प्राप्तौ धातुः विधिलिङ्गलकार उत्तमपुरुषः एकवचनम्। इति अव्ययः बुद्ध्या इकारान्तः स्त्रीलिङ्गः बुद्धिशब्दः तृतीया विभक्तिः एकवचनं। सः सर्वनामपुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनम्। उपायम् अकारान्तः पुल्लिङ्गः उपायशब्दः द्वितीया विभक्तिः एकवचनं। चिन्तितवान् तकारान्तः पुल्लिङ्गः चिन्तितवत् शब्दः प्रथमा विभक्तिः एकवचनम्। बिना पुरुषार्थ के कैसे भोजन प्राप्त करना चाहिए, ऐसा वह बुद्धि से उपाय को सोचा। तदनुरोधात् स कांश्चित् पशून् आहूयाब्रवीत्। तदनुरोधात् अकारान्तः पुल्लिङ्गः तदनुरोधशब्दः पंचमी विभक्तिः एकवचनं। सः सर्वनामपुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं। कांश्चित् अव्ययः पशून् उकारान्तः पुल्लिङ्गः पशुशब्दः द्वितीया विभक्तिः बहुवचनम्। आहूय अव्ययः अब्रवीत् ब्रूहि व्यक्तायां वाचि धातुः लङ्लकार प्रथमपुरुषः एकवचनम्। कांश्चित् विशेषणं पशून् विशेष्यः। उससे वह कुछ पशुओं को बुलाकर बोला, भो मित्राणि अहं युष्माकम् अधिपतिः। भो अव्ययः मित्राणि अकारान्तः नपुंसकलिङ्ग मित्रशब्दः संबोधन प्रथमा विभक्तिः बहुवचनम्। अहं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनं। युष्माकं सर्वनाम युष्मत् शब्दः षष्ठी विभक्तिः बहुवचनम्। अधिपतिः इकारान्तः पुल्लिङ्गः अधिपतिशब्दः प्रथमा विभक्तिः एकवचनं। हे मित्रों, मैं तुम्हारा स्वामी हूँ। न पुनः कदापि वयं कालः नयामः परस्परेषां समागमेन। न अव्ययः पुनः अव्ययः कदा अव्ययः अपि अव्ययः वयं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः बहुवचनं। कालम् अकारान्तः पुल्लिङ्गः कालशब्दः द्वितीया विभक्तिः एकवचनं। नयामः णीय प्रापणे धातुः लट्लकार उत्तमपुरुषः एकवचनं। परस्परेषां सर्वनाम पुल्लिङ्ग परस्परशब्दः षष्ठी विभक्तिः बहुवचनं। समागमेन अकारान्तः पुल्लिङ्गः समागमशब्दः तृतीया विभक्तिः एकवचनं। हम सब फिर एक दूसरे के साथ कभी समय को व्यतीत नहीं करते हैं। यूयं सततं भीतिग्रस्ताः नायाथ मत्समीपम्। यूयं सर्वनाम
युष्मत् शब्दः प्रथमा विभक्तिः बहुवचनं सततम् अकारान्तः नपुंसकलिङ्गः सतत शब्दः प्रथमा विभक्तिः एकवचनं भीतिग्रस्ताः अकारान्तः पुल्लिङ्गः भीतिग्रस्त शब्दः प्रथमा विभक्तिः बहुवचनं न अव्ययः आयाथ आङ् पूर्वक या प्रापणे धातुः लट् लकार मध्यमपुरुषः बहुवचनं मत्समीपम् अकारान्तः नपुंसकलिङ्गः मत्समीप शब्दः द्वितीया विभक्तिः एकवचनं। तुम सब हमेशा भयभीत मेरे समीप नहीं आते हैं। न युक्तम मित्रम विना जीवनम जगति न अव्ययः युक्तम अकारान्तः नपुंसकलिङ्गः युक्त शब्दः प्रथमा विभक्तिः एकवचनं मित्रम अकारान्तः नपुंसकलिङ्गः मित्र शब्दः द्वितीया विभक्तिः एकवचनं विना अव्ययः जीवनम अकारान्तः नपुंसकलिङ्गः जीवन शब्दः प्रथमा विभक्तिः एकवचनं जगति तकारान्तः नपुंसकलिङ्गः जगत् शब्दः सप्तमी विभक्तिः एकवचनं युक्तम विशेषणम जीवनम विशेष्यः। संसार में मित्र के बिना जीवन युक्त नहीं। उक्तम च जाड्यम धियो हरति योजयते हिताय मानोन्नतिं दिशति पापमपाकरोति चेतः प्रसादयति दिक्षु तनोति कीर्तिं सन्मित्रलक्षणमिदं प्रवदन्ति सन्तः। जाड्यम अकारान्तः नपुंसकलिङ्गः जाड्य शब्दः द्वितीया विभक्तिः एकवचनं धियः ईकारान्तः स्त्रीलिङ्गः धी शब्दः षष्ठी विभक्तिः एकवचनं हरति हरि हरणे धातुः लट् लकार प्रथमपुरुषः एकवचनं योजयते युजरि योगे धातुः लट् लकार प्रथमपुरुषः एकवचनं हिताय अकारान्तः नपुंसकलिङ्गः हित शब्दः चतुर्थी विभक्तिः एकवचनं मानोन्नतिम् इकारान्तः स्त्रीलिङ्गः मानोन्नति शब्दः द्वितीया विभक्तिः एकवचनं दिशति दिश अतिसर्जने धातुः लट् लकार प्रथमपुरुषः एकवचनं पापम् अकारान्तः नपुंसकलिङ्गः पाप शब्दः द्वितीया विभक्तिः एकवचनं अपाकरोति अप आङ् पूर्वक डुक्रियकरणे धातुः लट् लकार प्रथमपुरुषः एकवचनं चेतः सकारान्तः नपुंसकलिङ्गः चेतस् शब्दः द्वितीया विभक्तिः एकवचनं प्रसादयति प्रपूर्वक षड्लृ विसरणगत्यवसाधनेषु धातुः लट् लकार प्रथमपुरुषः एकवचनं दिक्षु शकारान्तः स्त्रीलिङ्गः दिश् शब्दः सप्तमी विभक्तिः बहुवचनं तनोति तनु विस्तारे धातुः लट् लकार प्रथमपुरुषः एकवचनं कीर्तिम् इकारान्तः स्त्रीलिङ्गः कीर्ति शब्दः द्वितीया विभक्तिः एकवचनं सन्मित्रलक्षणम् अकारान्तः नपुंसकलिङ्गः सन्मित्रलक्षण शब्दः प्रथमा विभक्तिः एकवचनं इदं सर्वनाम नपुंसकलिङ्ग इदं शब्दः प्रथमा विभक्तिः एकवचनं प्रवदन्ति प्रपूर्वक वद व्यक्तायां वाचे धातुः लट् लकार प्रथमपुरुषः एकवचनं सन्तः तकारान्तः पुल्लिङ्गः सत् शब्दः प्रथमा विभक्तिः बहुवचनं। इदं विशेषणं सन्मित्रलक्षणं विशेष्यः। मानस्य उन्नतिः मानोन्नतिः तां मानोन्नतिम् सन्मित्रस्य लक्षणं सन्मित्रलक्षणं सच्चासो मित्रश्च सन्मित्रः सन्मित्रस्य लक्षणं सन्मित्रलक्षणं बुद्धि की जड़ता को हरता है हित कार्यों में लगाता है सम्मान की उन्नति के लिए उपदेश करता है पापों को दूर हटाता है चित्त को प्रसन्न रखता है यश कीर्ति को चारों दिशाओं में फैलाता है यह सन्मित्र के लक्षण है ऐसा संत बोलते हैं। अतो अहम अद्य प्रभृति संवृत्तो युष्माकं वयस्यः अतः अव्ययः अहम सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनम् अद्य प्रभृति अव्ययः संवृत्तः अकारान्तः पुल्लिङ्गः संवृत्त शब्दः प्रथमा विभक्तिः एकवचनं युष्माकं सर्वनाम युष्मत् शब्दः षष्ठी विभक्तिः बहुवचनं वयस्यः अकारान्तः पुल्लिङ्गः वयस्य शब्दः प्रथमा विभक्तिः एकवचनम्। इसीलिए मैं आज से तुम्हारा मित्र हूँ।
एषः नः समयो यदस्माभिः सर्वैरेकमत्येन प्रवर्तितव्यं लब्धमात्रं च समं विभाज्यम्। एषः सर्वनामपुल्लिङ्ग एतत् शब्दः प्रथमाविभक्तिः एकवचनं, नः सर्वनाम अस्मत् शब्दः षष्ठीविभक्तिः एकवचनं, समयः अकारान्तः पुल्लिङ्गः समयशब्दः प्रथमाविभक्तिः एकवचनं, यत् अव्ययः अस्माभिः सर्वनाम अस्मत् शब्दः तृतीयाविभक्तिः बहुवचनं, सर्वैः सर्वनामपुल्लिङ्ग सर्वशब्दः तृतीयाविभक्तिः बहुवचनं, ऐकमत्येन अकारान्तः नपुंसकलिङ्ग ऐकमत्यशब्दः तृतीयाविभक्तिः एकवचनं, प्रवर्तितव्यम् अकारान्तः नपुंसकलिङ्ग प्रवर्तितव्यशब्दः प्रथमाविभक्तिः एकवचनं, लब्धमात्रम् अकारान्तः नपुंसकलिङ्ग लब्धमात्रशब्दः प्रथमाविभक्तिः एकवचनं, च अव्ययः समम् अव्ययः विभाज्यम् अकारान्तः नपुंसकलिङ्ग विभाज्यशब्दः प्रथमाविभक्तिः एकवचनं। एषः विशेषणं समयः विशेष्यः। विभाज्यं विशेषणं लब्धमात्रं विशेष्यः। यह हमारा नियम है कि हम सबके द्वारा एक मत से रहा जाना चाहिए और प्राप्त किया हुआ समान बांट लिया जाना चाहिए। अपि सम्मतमेतद् युष्माकमिति, अपि अव्ययः सम्मतम् अकारान्तः नपुंसकलिङ्ग सम्मतशब्दः प्रथमाविभक्तिः एकवचनं, एतत् सर्वनाम नपुंसकलिङ्ग एतत् शब्दः प्रथमाविभक्तिः एकवचनं, युष्माकं सर्वनाम युष्मत् शब्दः षष्ठीविभक्तिः बहुवचनम् इति अव्ययः। एतद् विशेषणं सम्मतं विशेष्यः। क्या तुम सबको यह सम्मत है? वृकशृगालतरक्षवः सविनयं सानन्दं चावदन्। वृकशृगालतरक्षवः उकारान्तः पुल्लिङ्गः, वृकशृगालतरक्षु शब्दः प्रथमाविभक्तिः बहुवचनं, सविनयम् अव्ययः, सानन्दम् अव्ययः, च अव्ययः, अवदन् वदव्यक्तायां वाच्य धातुः लङ्लकार प्रथमपुरुषः बहुवचनं। वृकश्च शृगालश्च तरक्षुश्च वृकशृगालतरक्षवः विनयेन सह सविनयम् आनंदेन सह सानंदम। भेड़िया, सियार और लकड़भग्गा सविनय और आनंद के साथ बोले। एवं एतन् महाराज, एवं अव्ययः एतत् सर्वनाम नपुंसकलिङ्ग एतत् शब्दः प्रथमाविभक्तिः एकवचनं, महाराज अकारान्तः पुल्लिङ्गः महाराज शब्दः संबोधन प्रथमाविभक्तिः एकवचनं। यह ऐसा ही महाराज, यद् भवतो मतं तदस्माकं हितं। यत् सर्वनाम नपुंसकलिङ्ग यत् शब्दः प्रथमाविभक्तिः एकवचनं, भवतः सर्वनाम पुल्लिङ्ग भवतु शब्दः षष्ठी विभक्तिः एकवचनं, मतम् अकारान्तः नपुंसकलिङ्ग मत शब्दः प्रथमाविभक्तिः एकवचनं, तत् सर्वनाम नपुंसकलिङ्ग तत् शब्दः प्रथमाविभक्तिः एकवचनं, अस्माकं सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः बहुवचनं, हितम् अकारान्तः नपुंसकलिङ्ग हित शब्दः प्रथमाविभक्तिः एकवचनं। जो आपका मत है वही हमारा हित है। अनुगृहीताः स्मो भवतो मित्रत्वेन। अनुगृहीताः अकारान्तः पुल्लिङ्गः, अनुगृहीत शब्दः प्रथमाविभक्तिः बहुवचनं, स्मः असभुवि धातुः लट्लकार उत्तमपुरुषः बहुवचनं, भवतः सर्वनाम पुल्लिङ्ग भवतो शब्दः षष्ठी विभक्तिः एकवचनं, मित्रत्वेन अकारान्तः नपुंसकलिङ्ग मित्रत्व शब्दः तृतीया विभक्तिः एकवचनं। आपके मित्रत्व से हम अनुगृहीत हुए। ततः सः पंचाननो ब्रवीत। ततः अव्ययः सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमाविभक्तिः एकवचनं, पंचाननः अकारान्तः पुल्लिङ्गः पंचानन शब्दः प्रथमाविभक्तिः एकवचनं, अब्रवीत ब्रूहि व्यक्तायां वाचि धातुः लङ्लकार प्रथमपुरुषः एकवचनं। सः विशेषणं पंचाननः विशेष्यः। पंचम विस्तृतम् आननं यस्य सः पंचाननः। वह सिंह बोला, आनयत तर्हि मृगमेकं येनाद्यैकत्र भोजनं भविष्यत्यस्माकमिति। आनयत णीय प्रापणे धातु आङ्पूर्वक णीय प्रापणे धातुः लोट्लकार मध्यमपुरुषः बहुवचनं, तर्हि अव्ययः मृगम् अकारान्तः पुल्लिङ्गः मृगशब्दः द्वितीया विभक्तिः एकवचनं, एकं
सर्वनामपुल्लिंग एकशब्दः द्वितीया विभक्तिः एकवचनं येन। सर्वनामपुल्लिंग यत् शब्दः तृतीया विभक्तिः एकवचनम् अद्य अव्ययः एकत्र अव्ययः भोजनम्। अकारान्तः नपुंसकलिंग भोजनशब्दः प्रथमा विभक्तिः एकवचनं भविष्यति। भूसत्तायां धातुः लृट् लकार प्रथमपुरुषः एकवचनम् अस्माकं। सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः बहुवचनम् इति अव्ययः। तो एक मृग लाओ जिससे आज एक ही स्थान पर हम सबका भोजन होगा। एतत् श्रुत्वा तैः पशुभिः कोऽपि पीनो मृगः विश्रब्धेन वचसा सिंहस्य मित्रत्वं त्वया प्राप्तव्यमिति आनीतस्तस्य समीपम्। एतत् सर्वनाम नपुंसकलिंग एतत् शब्दः द्वितीया विभक्तिः एकवचनं श्रुत्वा अव्ययः तैः सर्वनाम पुल्लिंग तत् शब्दः तृतीया विभक्तिः बहुवचनं पशुभिः उकारान्तः पुल्लिंगः पशु शब्दः तृतीया विभक्तिः बहुवचनं कः सर्वनाम पुल्लिंग किं शब्दः प्रथमा विभक्तिः एकवचनं पीनः अकारान्तः पुल्लिंगः पीन शब्दः प्रथमा विभक्तिः एकवचनं मृगः अकारान्तः पुल्लिंगः मृग शब्दः प्रथमा विभक्तिः एकवचनं विश्रब्धेन अकारान्तः पुल्लिंगः अकारान्तः नपुंसकलिंग विश्रब्ध शब्दः तृतीया विभक्तिः एकवचनं वचसा सकारान्तः नपुंसकलिंग वचस् शब्दः तृतीया विभक्तिः एकवचनं सिंहस्य अकारान्तः पुल्लिंगः सिंह शब्दः षष्ठी विभक्तिः एकवचनं मित्रत्वम्। अकारान्तः नपुंसकलिंग मित्रत्व शब्दः प्रथमा विभक्तिः एकवचनं त्वया सर्वनाम युष्मत् शब्दः तृतीया विभक्तिः एकवचनं प्राप्तव्यम् अकारान्तः नपुंसकलिंग प्राप्तव्य शब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः। आनीतः अकारान्तः पुल्लिंगः आनीत शब्दः प्रथमा विभक्तिः एकवचनं तस्य सर्वनाम पुल्लिंग तत् शब्दः षष्ठी विभक्तिः एकवचनं समीपम् अकारान्तः नपुंसकलिंग समीप शब्दः द्वितीया विभक्तिः एकवचनं। तैः विशेषणं पशुभिः विशेष्यः कः विशेषणं कः पीनः विशेषणे मृगः विशेष्यः विश्रब्धेन विशेषणं वचसा विशेष्यः। यह सुनकर उन पशुओं के द्वारा कोई मोटा हिरण तुम्हारे द्वारा सिंह का मित्रत्व प्राप्त किया जाना चाहिए ऐसा चुपचाप उस सिंह के समीप लाया गया। क्षणादेव व्यापादयत् तं स वनराजः। क्षणात् अकारान्तः पुल्लिंगः क्षण शब्दः पंचमी विभक्तिः एकवचनम् एव अव्ययः व्यापादयत् वि आङ्पूर्वक पदगतौ धातुः लङ्लकार प्रथमपुरुषः एकवचनं तं सर्वनाम पुल्लिंग तत् शब्दः द्वितीया विभक्तिः एकवचनं सः सर्वनाम पुल्लिंग तत् शब्दः प्रथमा विभक्तिः एकवचनं वनराजः अकारान्तः पुल्लिंगः वनराज शब्दः प्रथमा विभक्तिः एकवचनं सः विशेषणं वनराजः विशेष्यः वनस्य राजा वनराजः। वह सिंह उसको एक क्षण में मार दिया। शृगालस्तं चतुर्धा विभक्तुं यावत् पुरतो गच्छत् तावद् उच्चैरवदत् स सिंहः। शृगालः अकारान्तः पुल्लिंगः शृगाल शब्दः प्रथमा विभक्तिः एकवचनं तं सर्वनाम पुल्लिंग तत् शब्दः द्वितीया विभक्तिः एकवचनं चतुर्धा अव्ययः विभक्तुम् अव्ययः यावत् अव्ययः पुरतः अव्ययः अगच्छत् गम्लृ गतौ धातुः लङ्लकार प्रथमपुरुषः एकवचनं तावत् अव्ययः उच्चैः अव्ययः अवदत् वद व्यक्तायां वाचि धातुः लङ्लकार प्रथमपुरुषः एकवचनं सः सर्वनाम पुल्लिंग तत् शब्दः प्रथमा विभक्तिः एकवचनं सिंहः अकारान्तः पुल्लिंगः सिंह शब्दः प्रथमा विभक्तिः एकवचनं सः विशेषणं सिंहः विशेष्यः। चतुः प्रकारमिति चतुर्धा। सियार उसको चार भागों में विभाग करने के लिए जैसे ही आगे बढ़ा वैसे ही वह सिंह ऊंचा बोला। शृणुत रे सत्वाः मम भागोऽयमिति गृह्णामि प्रथममंशम् अहम्। शृणुत श्रुश्रवणे धातुः लोट्लकार मध्यमपुरुषः बहुवचनं रे अव्ययः सत्वाः अकारान्तः पुल्लिंगः सत्वशब्दः संबोधन प्रथमा विभक्तिः बहुवचनं मम सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनं भागः अकारान्तः पुल्लिंगः भागशब्दः प्रथमा विभक्तिः एकवचनम् अयं सर्वनाम पुल्लिंग इदं शब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः। गृह्णामि गृहु ग्रहणे धातुः लट्लकार उत्तमपुरुषः एकवचनं प्रथमम् अकारान्तः पुल्लिंगः प्रथमशब्दः द्वितीया विभक्तिः एकवचनं
अंशम् अकारान्तः पुल्लिङ्गः अंशशब्दः द्वितीया विभक्तिः एकवचनम् अहं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनम् अयं विशेषणं भागः विशेष्यः प्रथमं विशेषणम् अंशं विशेष्यः। हे पशुओं सुनो, यह मेरा भाग है, ऐसा मैं पहले अंश को लेता हूँ। द्वितीयोपि ग्रहीतव्यो मयैव। द्वितीयः अकारान्तः पुल्लिङ्गः द्वितीय शब्दः प्रथमा विभक्तिः एकवचनम् अपि अव्ययः ग्रहीतव्यः अकारान्तः पुल्लिङ्गः ग्रहीतव्यशब्दः प्रथमा विभक्तिः एकवचनं मया सर्वनाम अस्मत् शब्दः तृतीया विभक्तिः एकवचनम् एव अव्ययः। दूसरा भी मेरे द्वारा ही लिया जाना चाहिए। यतो मदीयेनैव विक्रमेण हतोऽयं मृगः। यतः अव्ययः मदीयेन अकारान्तः पुल्लिङ्गः मदीय शब्दः तृतीया विभक्तिः एकवचनम् एव अव्ययः विक्रमेण अकारान्तः पुल्लिङ्गः विक्रमशब्दः तृतीया विभक्तिः एकवचनं हतः अकारान्तः पुल्लिङ्गः हतः शब्दः प्रथमा विभक्तिः एकवचनम् अयं सर्वनाम पुल्लिङ्ग इदं शब्दः प्रथमा विभक्तिः एकवचनं मृगः अकारान्तः पुल्लिङ्गः मृगशब्दः प्रथमा विभक्तिः एकवचनं मदीयेन विशेषणं विक्रमेण विशेष्यः हतः अयं विशेषणे मृगः विशेष्यः। क्योंकि मेरे पराक्रम से ही यह हिरन मारा गया। एनं तृतीयं शकलं कररूपेण अर्पयत यूयं मे प्रकृतयो मह्यम्। एनं सर्वनाम पुल्लिङ्ग एतत् शब्दः द्वितीया विभक्तिः एकवचनं तृतीयम् अकारान्तः पुल्लिङ्गः तृतीय शब्दः द्वितीया विभक्तिः एकवचनं शकलम् अकारान्तः पुल्लिङ्गः शकलशब्दः द्वितीया विभक्तिः एकवचनं कररूपेण अकारान्तः पुल्लिङ्गः कररूपशब्दः तृतीया विभक्तिः एकवचनम् अर्पयत अर्पि धातुः लोट्लकार मध्यमपुरुषः बहुवचनं यूयं सर्वनाम युष्मत् शब्दः प्रथमा विभक्तिः बहुवचनं मे सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनं प्रकृतयः इकारान्तः स्त्रीलिङ्गः प्रकृतिशब्दः प्रथमा विभक्तिः बहुवचनं मह्यं सर्वनाम अस्मत् शब्दः चतुर्थी विभक्तिः एकवचनम् एनं तृतीयं विशेषणे शकलं विशेष्यः। इस तीसरे टुकड़े को तुम मेरी प्रजा मुझे कर रूप के द्वारा अर्पित करो, कर के रूप में अर्पित करो। तुरीयश्चासो खंडो रक्षणीयो मया। तुरीयः अकारान्तः पुल्लिङ्गः तुरीय शब्दः प्रथमा विभक्तिः एकवचनम् असौ सर्वनाम पुल्लिङ्ग अदस् शब्दः प्रथमा विभक्तिः एकवचनं खण्डः अकारान्तः पुल्लिङ्गः खण्डशब्दः प्रथमा विभक्तिः एकवचनं रक्षणीयः अकारान्तः पुल्लिङ्गः रक्षणीय शब्दः प्रथमा विभक्तिः एकवचनं मया सर्वनाम अस्मत् शब्दः तृतीया विभक्तिः एकवचनम् असौ विशेषणं तुरीयः विशेषणं खण्डः विशेष्यः रक्षणीयः विशेषणम्। यह चौथा टुकड़ा मेरे द्वारा रक्षणीय है। यतो विषमोऽयं कालः यतः अव्ययः विषमः अकारान्तः पुल्लिङ्गः विषमशब्दः प्रथमा विभक्तिः एकवचनम् अयं सर्वनाम पुल्लिङ्ग इदं शब्दः प्रथमा विभक्तिः एकवचनं कालः अकारान्तः पुल्लिङ्गः कालशब्दः प्रथमा विभक्तिः एकवचनं विषमः अयं विशेषणे कालः विशेष्यः। क्योंकि यह प्रतिकूल समय है। आपदर्थे ननु सद्य एव उपायो विधेयः। आपदर्थे अकारान्तः पुल्लिङ्गः आपदर्थ शब्दः सप्तमी विभक्तिः एकवचनं ननु अव्ययः सद्यः अव्ययः एव अव्ययः उपायः अकारान्तः पुल्लिङ्गः उपाय शब्दः प्रथमा विभक्तिः एकवचनं विधेयः अकारान्तः पुल्लिङ्गः विधेय शब्दः प्रथमा विभक्तिः एकवचनम्। आपदः अर्थः आपदर्थः तस्मिन् आपदर्थे। आपत्ति के लिए निश्चय ही शीघ्र ही उपाय किया जाना चाहिए। श्वो यत्किमपि लप्स्यते तस्य समाना भागा अस्माभिर्गृहीतव्याः। श्वः अव्ययः यत् सर्वनाम नपुंसकलिङ्ग यत् शब्दः प्रथमा विभक्तिः एकवचनं किं सर्वनाम नपुंसकलिङ्ग किं शब्दः प्रथमा विभक्तिः एकवचनम् अपि अव्ययः लप्स्यते दुर्लभश् प्राप्तो धातुः कर्मणि लृट् लकार प्रथमपुरुषः एकवचनं तस्य
सर्वनाम नपुंसकलिंग तत्शब्दः षष्ठी विभक्तिः एकवचनं समानाः अकारान्तः पुल्लिङ्गः समानशब्दः प्रथमा विभक्तिः बहुवचनं भागाः अकारान्तः पुल्लिङ्गः भागशब्दः प्रथमा विभक्तिः बहुवचनं अस्माभिः सर्वनाम अस्मत् शब्दः तृतीया विभक्तिः बहुवचनं ग्रहीतव्याः अकारान्तः पुल्लिङ्गः ग्रहीतव्यशब्दः प्रथमा विभक्तिः बहुवचनं समानाः विशेषणं भागाः विशेष्यः। कल जो कुछ भी हमारे द्वारा प्राप्त किया जाएगा उसके समान भाग लिए जाने चाहिए। गच्छताधुना स्वस्वस्थानमिति। गच्छत गमलरि गतौ धातुः लोट् लकार मध्यमपुरुषः बहुवचनम् अधुना अव्ययः स्वस्वस्थानम् अकारान्तः नपुंसकलिङ्गः स्वस्वस्थानशब्दः द्वितीया विभक्तिः एकवचनम् इति अव्ययः। अब अपने अपने स्थान जाओ। अन्येद्युरपि तथैवाचरितं सिंहेन। अन्येद्युः अव्ययः अपि अव्ययः तथैव अव्ययः आचरितम् अकारान्तः नपुंसकलिङ्गः आचरितशब्दः प्रथमा विभक्तिः एकवचनं सिंहेन अकारान्तः पुल्लिङ्गः सिंहशब्दः तृतीया विभक्तिः एकवचनं। दूसरे दिन भी सिंह के द्वारा वैसा ही आचरण किया गया। अनेन क्रमेण स पंचाननः प्रतिदिनं विनायासं प्राप्नोत् पर्याप्तं भोजनम्। अनेन सर्वनाम पुल्लिङ्ग इदं शब्दः तृतीया विभक्तिः एकवचनं क्रमेण अकारान्तः पुल्लिङ्गः क्रमशब्दः तृतीया विभक्तिः एकवचनं सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं पंचाननः अकारान्तः पुल्लिङ्गः पंचानन शब्दः प्रथमा विभक्तिः एकवचनं प्रतिदिनम् अव्ययः विनायासं विना अव्ययः आयासम् अकारान्तः पुल्लिङ्गः आयास शब्दः द्वितीया विभक्तिः एकवचनं प्राप्नोत् प्रपूर्वक आप्लृ व्याप्तो धातुः लङ्लकार प्रथमपुरुषः एकवचनं पर्याप्तम् अकारान्तः नपुंसकलिङ्गः पर्याप्तशब्दः द्वितीया विभक्तिः एकवचनं भोजनम् अकारान्तः नपुंसकलिङ्गः भोजनशब्दः द्वितीया विभक्तिः एकवचनम्। अनेन विशेषणं क्रमेण विशेष्यः सः विशेषणं पंचाननः विशेष्यः पर्याप्तं विशेषणं भोजनं विशेष्यः। इस क्रम से वह सिंह प्रतिदिन बिना पुरुषार्थ के ही पर्याप्त भोजन प्राप्त किया। ततो वृकेणोक्तम् ततः अव्ययः वृकेण अकारान्तः पुल्लिङ्गः वृकशब्दः तृतीया विभक्तिः एकवचनम् उक्तम् अकारान्तः नपुंसकलिङ्गः उक्तशब्दः प्रथमा विभक्तिः एकवचनम्। उसके बाद भेड़िए के द्वारा कहा गया सखे श्रृगाल केयम नीतिः। सखे इकारान्तः पुल्लिङ्गः सखी शब्दः संबोधन प्रथमा विभक्तिः एकवचनं श्रृगाल अकारान्तः पुल्लिङ्गः श्रृगालशब्दः संबोधन प्रथमा विभक्तिः एकवचनं का सर्वनाम स्त्रीलिंग किम शब्दः प्रथमा विभक्तिः एकवचनम् इयं सर्वनाम स्त्रीलिंग इदं शब्दः प्रथमा विभक्तिः एकवचनं नीतिः इकारान्तः स्त्रीलिंगः नीति शब्दः प्रथमा विभक्तिः एकवचनं। सखे विशेषणं श्रृगाल विशेष्यः। का इयं विशेषणे नीतिः विशेष्यः। हे मित्र श्रृगाल, यह कैसी नीति है? यह कौन सी नीति है? दिने दिने अस्माभिरानीतं भक्ष्यम् अजो केसरी खादति स्वयमेव। दिने अकारान्तः नपुंसकलिङ्ग दिनशब्दः सप्तमी विभक्तिः एकवचनम् अस्माभिः सर्वनाम अस्मत् शब्दः तृतीया विभक्तिः बहुवचनम् आनीतम् अकारान्तः नपुंसकलिङ्ग आनीतशब्दः द्वितीया विभक्तिः एकवचनं भक्ष्यम् अकारान्तः नपुंसकलिङ्ग भक्ष्यशब्दः द्वितीया विभक्तिः एकवचनम् असौ सर्वनाम पुल्लिंग अदस् शब्दः प्रथमा विभक्तिः एकवचनं केसरी नकारान्तः पुल्लिंगः केसरीन् शब्दः प्रथमा विभक्तिः एकवचनं खादति खाद्रिभक्षणे धातुः लट्लकार प्रथमपुरुषः एकवचनं स्वयं अव्ययः एव अव्ययः। प्रतिदिन हमारे द्वारा लाया गया भोजन वह सिंह स्वयं खाता है। एतादृशेन राज्ञा किमस्माकं प्रयोजनम्। एतादृशेन अकारान्तः पुल्लिङ्गः एतादृशशब्दः तृतीया विभक्तिः एकवचनं राज्ञा नकारान्तः पुल्लिङ्गः राजन् शब्दः तृतीया विभक्तिः एकवचनं किं सर्वनाम नपुंसकलिङ्ग किं शब्दः प्रथमा विभक्तिः एकवचनम् अस्माकं सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः
बहुवचनं प्रयोजनम् अकारान्तः नपुंसकलिङ्ग प्रयोजनशब्दः प्रथमा विभक्तिः एकवचनम् एतादृशेन विशेषणं राज्ञा विशेष्यः किं विशेषणं प्रयोजनं विशेष्यः। इस प्रकार के राजा से हमारा क्या प्रयोजन। कथयामो अद्य तस्मै सर्वोऽयं तव विभारो गर्ह्य इति। कथयामः कथवाक्य प्रबंधे धातुः लट्लकार उत्तम पुरुषः बहुवचनम् अद्य अव्ययः तस्मै सर्वनाम पुल्लिंग तत्शब्दः चतुर्थी विभक्तिः एकवचनं सर्वः सर्वनाम पुल्लिंग सर्वशब्दः प्रथमा विभक्तिः एकवचनम् अयं सर्वनाम पुल्लिंग इदं शब्दः प्रथमा विभक्तिः एकवचनं तव सर्वनाम युष्मत् शब्दः षष्ठी विभक्तिः एकवचनं व्यवहारः अकारान्तः पुल्लिङ्गः व्यवहार शब्दः प्रथमा विभक्तिः एकवचनं गर्ह्यः अकारान्तः पुल्लिङ्गः गर्ह्य शब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः। सर्वः अयं गर्ह्यः विशेषणानि व्यवहारः विशेष्यः। आज उससे कहते हैं कि यह सारा तुम्हारा व्यवहार निंदनीय है। तरक्षुश्रृगालौ ततो वदताम् तरक्षुश्रृगालौ अकारान्तः पुल्लिङ्गः तरक्षुश्रृगाल शब्दः प्रथमा विभक्तिः द्विवचनं ततः अव्ययः अवदताम् वद व्यक्तायां वाचि धातुः लङ्लकार प्रथमपुरुषः द्विवचनं तत् तरक्षुश्च श्रृगालश्च तरक्षुश्रृगालौ। लखड़भग्गा और सियार दोनों बोले तथा तथा अव्ययः वैसे ही। सम्मत आवयोस्तवाभिप्रायः सम्मतः अकारान्तः पुल्लिङ्गः सम्मत शब्दः प्रथमा विभक्तिः एकवचनं आवयोः सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः द्विवचनं तव सर्वनाम अस्मत् शब्दः सर्वनाम युष्मत् शब्दः षष्ठी विभक्तिः एकवचनम् अभिप्रायः अकारान्तः पुल्लिङ्गः अभिप्राय शब्दः प्रथमा विभक्तिः एकवचनं सम्मतः विशेषणम् अभिप्रायः विशेष्यः। हम दोनों को तुम्हारा अभिप्राय सम्मत है। त्वाम अनुसरावस्तत्र इति त्वाम सर्वनाम युष्मत् शब्दः द्वितीया विभक्तिः एकवचनम् अनुसरावः अनुपूर्वक श्रीगतौ धातुः लट्लकार उत्तमपुरुषः द्विवचनं तत्र अव्ययः इति अव्ययः। हम दोनों तुम्हारा अनुसरण करते हैं। अन्येद्युस्तेषां तन्मनोगतं ज्ञात्वा स केसरी तानेव व्यापादयत्। अन्येद्युः अव्ययः तेषां सर्वनाम पुल्लिंग तत्शब्दः षष्ठी विभक्तिः बहुवचनं तत् सर्वनाम नपुंसकलिंग तत्शब्दः द्वितीया विभक्तिः एकवचनं मनोगतम् अकारान्तः नपुंसकलिंग मनोगत शब्दः द्वितीया विभक्तिः एकवचनं ज्ञात्वा अव्ययः सह सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनं केसरी नकारान्तः पुल्लिंगः केसरी शब्दः प्रथमा विभक्तिः एकवचनं तान् सर्वनाम पुल्लिंग तत्शब्दः द्वितीया विभक्तिः बहुवचनम् एव अव्ययः व्यापादयत् वि आङ् पूर्वक पदगतौ धातुः लङ्लकार प्रथमपुरुषः एकवचनं तत् विशेषणं मनोगतं विशेष्यः सह विशेषणं केसरी विशेष्यः। दूसरे दिन उनके उस मनोगत को जानकर वह सिंह उन्हीं को मार दिया। कुलीनैः सह संपर्कं पंडितैः सह मित्रतां ज्ञातिभिश्च समं मेलं कुर्वाणो न विनश्यति। कुलीनैः अकारान्तः पुल्लिङ्गः कुलीन शब्दः तृतीया विभक्तिः बहुवचनं सह अव्ययः संपर्कम् अकारान्तः पुल्लिङ्गः संपर्क शब्दः द्वितीया विभक्तिः एकवचनं पंडितैः अकारान्तः पुल्लिङ्गः पंडित शब्दः तृतीया विभक्तिः बहुवचनं सह अव्ययः मित्रताम् आकारान्तः स्त्रीलिङ्गः मित्रता शब्दः द्वितीया विभक्तिः एकवचनं ज्ञातिभिः इकारान्तः पुल्लिङ्गः ज्ञाति शब्दः तृतीया विभक्तिः बहुवचनं च अव्ययः समम् अव्ययः मेलम् अकारान्तः पुल्लिङ्गः मेल शब्दः द्वितीया विभक्तिः एकवचनं कुर्वाणः अकारान्तः पुल्लिङ्गः कुर्वाण शब्दः प्रथमा विभक्तिः एकवचनं न अव्ययः विनश्यति विपूर्वक णश अदर्शने धातुः लट्लकार प्रथमपुरुषः एकवचनं।
कुले जातः इति कुलीनः, पंडा संजाता अस्य इति पंडितः, तैः पंडितैः। कुलीनों के साथ संपर्क, पंडितों के साथ मित्रता, बंधुओं के साथ मिलन करता हुआ व्यक्ति नष्ट नहीं होता है। इति एकादशः पाठः।